पुनः अनुपनीतधर्माः निरूप्यन्ते। अर्थात् यस्य उपनयनं न सञ्जातं सः अनुपनीतो भवति। तस्यापि बालकस्य केचन धर्माः भवन्ति। अतः उच्यते धर्माः अनुपनीतस्य चूडान्ता उदिता इह प्रसंगादभिधीयन्ते धर्मास्तस्यैव केचन। एतावत्पर्यन्तं यः अनुपनीतः वर्तते तस्य बालकस्य पुनः चूडापर्यन्तं चूडान्ताः धर्माः यद्यपि उक्ताः, इदानीं प्रसंगवशात् अनुपनीतबालकस्यापि केचन विशेषधर्माः उच्यन्ते इति लिख्यते। तत्र गौतममुनिः एवं वदति। प्रागुपनयनात् कामाचारवत् अभक्ष इति कामाचारवादभक्ष इति कामाचारः स्वेच्छाचरणं अनन्तरं कामवादः अश्लीलनृत्यादिभाषणं कामभक्षः परिष्कृतान्नादिभोजनम् एतेषु प्रागुपनयनात् न दोष इत्यभिप्रायः। इदानीं यद्यपि उपनयनं भवति कदा इति उत्तरत्र तल्लिख्यते। 8 वर्षे ब्राह्मणम् उपनीता इति वर्तते। गर्भाष्टमे वर्षे बालकस्य उपनयनं भवति। तत्पूर्वं तेषां बालकानां कृते एते धर्माः वर्तन्ते। अर्थात् कामचारः इति उच्यते। कामचारः इत्यस्य अर्थः कः? यथा बालकस्य मनसि यदिष्टं भवति तथा कर्तुं शक्यते। गमनम् आगमनं धावनं शौचम् आचमनम् इत्यादि निर्बन्धाः तस्य बालकस्य कृते न भवन्ति। अर्थात् ग्राम्यभाषां वदति, लज्जां नैव प्रदर्शयति, जुगुप्साविषयकभाषणानि करोति। एवं कामभक्षः सः। अर्थात् ह्यस्तम् अन्नं यद्वर्तते तद्भक्षयति। अर्थात् अद्य यत् अन्नं क्रियते अस्माभिः तदन्नमेव भगवतः निवेदनं विधाय अनन्तरमेव भक्षणं करणीयम् इति उपनीतवटूनां कृते नियमो वर्तते। परन्तु यः अनुपनीतो वर्तते सः किं करोति? ह्यस्तनस्य अन्नस्यापि भक्षणं करोति। सः अपि च मातापितृभिः यत् भुक्तं वर्तते तदुच्छिष्टं भवति। तदुच्छिष्टम् अन्नमपि सः भोक्तुम् अर्हो भवति। एवं कामचारः कामवादः कामभक्षः एतत् सर्वम् उपनयनात् पूर्वं यदि करोति बालकः तर्हि दोषो नास्ति इति उच्यते। बालकानां कृते दोषः न भवति। सः अन्यैः यद्भुक्तं वर्तते तदुच्छिष्टं भवति। तस्य पुनः अस्माभिः भोजनं न करणीयं। परन्तु अनुपनीतबालकस्य तथा नियमो नास्ति। विष्णुपुराणेऽपि उक्तं भक्ष्या भक्ष्ये तथा पेये वाच्या वाच्ये तथा नृते अस्मिन् काले न दोषः स्यात् यावन्न उपनीयते। विष्णुपुराणे एवम् उक्तं यः पुरुषः द्विजातौ समुत्पन्नः तस्य उपनयनपर्यन्तं यत् इदम् अन्नं भक्षणीयम् इदम् अन्नं न भक्षणीयम् इति नियमः तस्य नास्ति। यथेच्छं सः भक्षयितुम् अर्हति। अपि च अपेयमपि पानं करोति सः। अयोग्यं वदति, अपि च मिथ्यां वदति। एतत् सर्वम् उपनयनपर्यन्तं सोढुं शक्यते। बालकस्य वचनानि अथवा तस्य चेष्टाः इत्यादिकं सर्वमपि उपनयनपर्यन्तं सोढुं शक्यते।
तावत्पर्यन्तं यद्यदाचरितं तेन तस्य दोषोऽपि न भवति इति उच्यते। न च अपेयः इत्यस्य अर्थः कः? अपेयं भवति मद्यं, मद्यपानं न करणीयम् इति वर्तते। उपनयनात् पूर्वं मद्यपानं कर्तुं शक्यते वा? अपेयमपि पेयं भवति इति उक्तम्, अतः मद्यपानं कर्तुं शक्यते वा इति प्रश्ने न च अपेय इत्यनेन मद्यपादानापेपि न दोषः इति न शङ्कनीयम्। एवं चेत् अपेयं भवति मद्यम् अपि पातुं शक्यते वा उपनयनात् पूर्वम् इति चेत् न, तथा नास्ति। न ह्यस्य विद्यते कर्म किञ्चित् आमौञ्जीबन्धना वृत्त्या शूद्रतमस्तावत् यावत् वेदेन जायते इति वसिष्ठवचनविरोधात्। अतः वसिष्ठः वदति मौञ्जीबन्धनम् उपनयनम् इति यद्वर्तते तत्पूर्वं द्विजातीनां पुनः अन्यत् विशेषं कर्म नास्ति। यावत्पर्यन्तम् उपनयनं न भवति तावत्पर्यन्तं वेदाध्ययनं कर्तुं तस्य अधिकारो नास्ति। यावत्पर्यन्तं वेदाभ्यासं न करोति तावत्पर्यन्तं द्विजातौ समुत्पन्नः यः मानवः वर्तते सः पुनः वृत्त्या शूद्रसमान एव भवति सः। अतः अर्थात् कर्माचरणमित्यादिकं शूद्राः यथा आचरणं कुर्वन्ति तथा आचरणं सः बालकः करोति, तत्र दोषो नास्ति इति उच्यते। यद्यपि उपनयनात् पूर्वमपि जात्या सह द्विजः एव, एवञ्च द्विजत्वस्य यन्नाशकं भवति, द्विजत्वनाशकं किं? मद्यपानम्। यदि मद्यपानं क्रियते चेत् सः द्विजः एव न भवति। ब्राह्मणस्तु दूरोपासः, ब्राह्मणः न भवत्येव, द्विजोऽपि न भवति। अतः द्विजत्वनाशकं भवति मद्यपानम्। अतः उपनयनात् पूर्वं बालकस्य अपेयमपि पेयं भवति इति कथने ओह मद्यपानमपि कर्तुं शक्यते वा इति प्रश्नः न करणीयः। मद्यपानं पुनः द्विजत्वनाशकं भवति, अतः पेयम् इति नार्थः। अपेयं नाम किम्? इदानीम् अस्माभिः चषकं स्वीकृत्य अर्धचषकं यावत् जलं पीतम्, अर्धं जलं चषकमध्ये अवशिष्टम् अथवा क्षीरम् अवशिष्टम्। यदि बालकः इच्छति उपनयनात् पूर्वं सः बालकः उच्छिष्टं यत् पयः वर्तते तत् पातुं शक्नोति। परन्तु उपनयनानन्तरं यदुच्छिष्टं भवति, अन्नं वा पायसं वा अन्यः यः कोऽपि आहारपदार्थो वा यदि उच्छिष्टं भवति, उच्छिष्टस्य पदार्थस्य भक्षणं न करणीयम् उपनयनानन्तरं। द्विजातीनां कृते अयं नियमो वर्तते। परन्तु तत्पूर्वं यद्यपि उपनयनानन्तरम् अपेयं भवति क्षीरं, यदि भ्रात्रा अर्धं क्षीरं पीतम् अर्धम् अवशिष्टं, किं तदर्धम् अनुपनीतबालकः पातुं शक्नोति वा? शक्नोति, तत्पेयं भवति। यद्यपि उपनयनानन्तरं पुनः तत् न पेयं भवति। अतः मातृभोजनम् इति उपनयनमध्ये तदैव क्रियते। तावत्पर्यन्तं मातुः उच्छिष्टं यद्भवति तदपि भक्षयितुं शक्यते। पितरुच्छिष्टम् अन्यैः उच्छिष्टं यद्यद्दीयते तदपेयमपि तदानीं पातुं भोक्तुं शक्यते। परन्तु उपनयनानन्तरं तत् अपेयमेव भवति, उच्छिष्टं न पातव्यम्। परन्तु अपेयमपि पेयम् इति शब्दमात्रं वर्तते, तेन मद्यम् अपेयं वर्तते। मद्यमपि पातुं शक्यते वा इति प्रश्नः न करणीयः। यतः सः बालकः उपनयनात् पूर्वमपि द्विजः एव वर्तते।
अतः यदि मद्यपानं क्रियते तर्हि द्विजत्वस्यैव मद्यपानं नाशकं भवति, अतः तन्निपेयम् इति उच्यते। तथैव मद्यपानादिकं न करणीयम्। अपि च स्वेच्छया यदि सः मद्यपानादिकं करोति तर्हि द्विजसंस्कारस्य सः अर्हो न भवति। यदि पश्चात्तापेन कदाचित् तप्तो भवति, विशेषप्रायश्चित्तं यदि स्वीक्रियते तेन सः शुद्धो भवति। द्विजसंस्कारस्य उपनयनस्य सः अर्हो भवति इति वसिष्ठस्य वचनस्य विरोधः भवति इति दृष्ट्या द्विजसंस्कारस्य यः योग्यो भवति स तु पुरुषः मद्यपानादिकं न करणीयम्, अपेयं पेयं तस्य कदापि न भवति इति उच्यते। नियमान्तरराहित्यं गौतमोऽपि अवदत् तथा यथोपपादमूत्रपुरीशो भवेत् इति। उदन्मुखो दिवारात्रो दक्षिणाभिमुखो भवेत् इति। दिग्विशेषनियमादिकं विना मूत्रपुरीश उत्सर्जनं कुर्यात् इत्यर्थः। अनुपनीतः यः बालकः वर्तते तस्य इतरनियमाः नास्ति इति गौतमः वदति। सः किं वदति? स्वानुकूलं यद्भवति नियमविशेषं न स्वीकृत्य स्वानुकूलं यद्भवति तथा सः मूत्रविसर्जनं मलविसर्जनम् इत्यादिकमपि सः स्वेच्छानुसारं सः कर्तुमर्हति इति गौतमस्य वाक्यस्य अभिप्रायः। परन्तु शास्त्रे किमुच्यते? उपनयनानन्तरं कथं मूत्रविसर्जनादिकं करणीयम् इति चेत् सः यः द्विजसंस्कारस्य योग्यो भवति, उपनयनं स्वीकर्तुं यः बालकः सिद्धो वर्तते, तस्य बालकस्य एते नियमाः अवश्यं भविष्यत्येव। तदुच्यते सामान्यतो ब्रह्मचारी उच्यते। सामान्यतो ब्रह्मचारी ब्रह्मभावप्रसक्तितः गौतमो अनुपुनीतस्य विशेषं क्वचिदब्रवीत्। इदानीं गौतमः अनुपनीतस्य ब्रह्मचारिणः कृते विशेषधर्मं वदति इत्यर्थः। अनुपनीतः उत्तरत्र ब्रह्मचारी भवति, ब्राह्मणः अपि भवति, परन्तु तदानीं सामान्यब्रह्मचारी इत्येव परिगृणीयात्। गौतमः एवं वदति। अनुपनीतस्य केचन विषये केचन विशेषाः धर्माः भवन्ति। अनुपनीतः द्विजातीयः यः माणवकः वर्तते, वटुः वर्तते, तस्य किञ्चित् भक्षणानन्तरम् अथवा जलपानानन्तरम् आचमनं करणीयम् इति यद्यपि अस्माकं गृहस्थानां कृते सम्यक् वर्तते नियमः, परन्तु तस्य पुनः इदानीम् अनुपनीतबालकस्य पुनः आचमनादि कर्तव्यं नास्ति इत्युच्यते। अपि च इति कल्पप्रकारः। अनेन कल्पमात्रनिषेधेन आचमननिमित्तेषु आचमनमात्रम् अस्ति इति विज्ञायते। अनन्तरम् एतद् उच्यते सामान्यतो ब्रह्मचारी ब्रह्मभावप्रसक्तितः गौतमो अनुपनीतस्य विशेषं क्वचिदब्रवीत् नास्याचमनं कल्पो विद्यते इति कल्पप्रकारः। अपि च गौतमः मलमूत्रविसर्जनादिकं तत्र अनुपनीतस्य करणीयम् इति उक्तवान्, परन्तु अयं नियमो वर्तते मूत्रविसर्जनस्यापि शास्त्रेषु उक्तं। दिवसकाले पुनः अस्माभिः स्नानगृहं गत्वा अथवा
शौचालयं गत्वा तत्र उत्तराभिमुखो भूत्वा मूत्रस्य विसर्जनं करणीयं। मलमूत्राणां विसर्जनं प्रातःकाले पुनः उत्तराभिमुखो भूत्वा मूत्रविसर्जनादिकं कुर्यात्। रात्रौ पुनः दक्षिणाभिमुखो भूत्वा तत्र मूत्रविसर्जनादिकं तदानीं करणीयम् इति विशेषः नियमः वर्तते। रात्रौ दक्षिणाभिमुखः मते पुनः दिवसे उत्तराभिमुखः सन् मूत्रादीनां विसर्जनं करणीयं। दिग्विशेष नियमो नास्ति कस्य अनुपनीतस्य इति तत्र उक्तम्। यतोपपादमूत्रपुरीषः इति अयमेव अर्थः। अनुपनीतः ब्रह्मचारी ब्राह्मणो भवति, अतः ब्रह्मचारी इत्येव सः तं परिगृह्णीयात्। परन्तु गौतमः वदति अनुपनीतस्य केषुचित् विषयेषु विशेषधर्मः वर्तते। तत् कथम् इति चेत् उच्यते अनुपनीतः द्विजजातीयः माणवकः यः वर्तते तस्य पुनः आचमनकल्पादिकं नास्ति इति गौतमवचनस्य अभिप्रायः। आचमनादिकं पुनः पुनः करणीयम् इति नियमो नास्ति इति गौतमस्य वचनम्। कल्प इति वर्तते अत्र। कल्प इत्यस्य अर्थः कः इति चेत् प्रकारः इत्यर्थः। विद्युक्त आचमनं नास्ति इति लिख्यते। सामान्य आचमनं वर्तते एव। एवञ्च अनेन वाक्येन विद्युक्तम् आचमनं यद्वर्तते तदेव आचमनं तस्मिन्नेव काले निषिद्धं तावदेव इति उच्यते। आचमनप्रकारनिषेध एव तत्र उल्लिखितो वर्तते। आचमननिमित्तं यदा यदा उपलभ्यते तदानीं सामान्यरीत्या आचमनं करणीयम् इति ज्ञायते। तस्मादेव आचमनं यः आचमनं कृतवान् तस्य अनुपनीतस्य स्पर्शो यदि भवति तथापि पिता इत्यादीनां कृते अशुद्धिः नास्ति इति गौतमः अब्रवीत्। सः गौतमस्य अयमेव अभिप्रायो वर्तते। अतः तस्य स्पर्शेण अस्य आशोच इत्यादिकं न भवति। तस्य स्पर्शेण मातापितॄणां अशुचित्वं नास्ति इति गौतमः वदति। आचमनकल्पो विद्यत इति कल्पप्रकारः। अनेन कल्पमात्रनिषेधेन आचमननिमित्तेषु आचमनं मात्रम् अस्ति इति विज्ञायते। आचमनमात्रम् अस्ति इति विज्ञायते। अत एव आशोचान्तं स्पर्शे पित्रादेः अशुद्धिर्नास्ति इत्याह गौतमः। न तदुपस्पर्शनाद् अशौचम् इति। एवञ्च तन्मात्रेण तावन्मात्रेण तस्य शुद्धत्वात् इत्यर्थः। अस्य अर्थस्तु अस्माभिः प्रतिपादितो वर्तते। तस्य संस्पर्शेण अशौच नास्ति अवगच्छति इति लिखितं वर्तते। तस्मात् तस्य स्पर्शेन पिता इत्यादीनां कृते पिता इत्यादीनामपि अशुचित्वं नास्ति इत्यभिप्रायः। हरे नमः। श्रीकृष्णार्पणमस्तु।